Hare Krishna. Hare Krishna, Dandavat Pranam to all the devotees gathered here for the Ekadasi Shloka recitation. Let us start with Mangalacharan. Hare Krishna, Meera Mataji. Hare Krishna. Oh, Ajnanatimidandhasya Jnananjanashalakaya Chakshur Unmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sapitam Yena Bhutale Swayam Rupa Kadamahyam Dadati Swapadantikam. Vandeham Shri Guru Shri Yutapadakkamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha. He Krishna Karuna Sindho Dinabandho Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute. Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanusute Devi Pranamami Hari Priye. Vancha kalpatarobhyascha Kripa Sindhubhya eva cha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha. Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaurabhakta Vrinda. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. On the auspicious Uttana Ekadashi, we will be listening to the Gita Mahatmya. Yes, Mataji, please continue. Gita Shastramidam Punyam Yapatet Prayatapuman Vishnu Padam Avapnoti Bhayashakadi Varjitaha. One who with a regulated mind recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is Atvaya, free from the mundane qualities based on fear and lamentation. गीताध्यायनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds
will not act upon him. Maline mochanam pumsam jalasnanam dine dine Sakrit Geetamrita Snanam Samsaramala Nashanam. One may cleanse herself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. गीतासु गीतकर्तव्या किमन्ये शास्त्रविस्तरै या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamruta sarvasvam Vishnuvaktradvini smrutam Gita gangodakam pitva punarjanma navedyate. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishado gavo dogda gopalanandanaha partho vatsa sudhir bhokta dugdam gitamruha mritam mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf. The beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of that milk. Ekam shastram devaki putra geetam eko devo devaki putra eva eko mantra tasya namani yani karma pyekam tasya devasya seva. There need be only one holy scripture, the divine Gita sung by Lord Sri Krishna. Only one worshipable Lord, Lord Sri Krishna. Only one mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, devotional service unto that supreme worshipable Lord, Sri Krishna. Hare Krishna. Hare Krishna. Thank you so much, Mataji. Thank you. Hare Krishna, Mataji. Hare Krishna, Mataji. Yes, Mataji, please start. Om Shri Krishna Paramatmane Namaha. Srimad Bhagavad Gita Atha Prathamodhyayah Arjuna Vishada Yogaha. Dhritarashtra Uvacha Dharma Kshetre Guru Kshetre Samaveda Yuyossavaha Mamaka Pandava Chaiva
किमकुर्वद सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमगतीं समूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमताम् अत्र शूरा महेश्वासा भीमार्जुन समायुधे युधानो विराडश्च नृपतश्च मकारतः कृष्णकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुषित् कुन्तिभोजश्च कैप्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव मकारताः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञातं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तथैव च अन्ये च बहवः सूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युक्तविशारदाः अपर्याप्तं ततस्माकं बलं भीमाभिरक्षितं पर्याप्तं विदम् एतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्मम् एवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुवृत्तपितामहः सिंहनादं पिनत्योच्चैः सङ्गं तत्मौ प्रतापवान् तथा सङ्गाच्च पेर्यश्च वनवानककोमुखाः सकसैवाप्यहन्यन्त ससप्ततुमुलोऽभवत् तथा स्वेदैर्युक्ते मगधिस्यन्तने स्थितौ माधवः पाण्डवश्चैव दिव्यौ सङ्गप्रतपदुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं तत्मौ महासङ्गं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सकदेवश्च सुकोशमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराडश्च सात्यकिच्चापराजितः नृपतो द्रौपदेयाश्च सर्वसप्रतिपीपते सौभद्रश्च महाबाहुः नन्दान् तत्मौ पृथक् पृथक् सघोषो दातराष्ट्राणां हृदयानि व्यतारयत् नभश्च पृथिवीं चैव तुमुलोऽप्यनुनादयन् अध व्यवस्थितान् दृष्ट्वा दातराष्ट्रान् कविध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इदमागमतीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये स्थापयित्वा रथं स्थापय अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावत् एतान्निरीक्षेकं योद्धुं कामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेक्षेकं येऽत्र समागताः दातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियसि केशवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां समकीर्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरून् इति तत्र पश्य स्थितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा वसुरान् सुकृतश्चैव सेनयोरुभयोरपि तान् शमिष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परया विष्णो विषीतन् इदमब्रवीत् अर्जुन उवाच ग्रीष्मेमं स्वजनं कृष्ण युत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यते वेपदुश्च शरीरे मे रोम अष्टश्च जायते गाण्डीवं संसदे अस्तात् त्वच्चैव परितय्यते न च शक्नोमवस्थातुं प्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि अथवा स्वजनम् आगमे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैतीवितेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युक्ते प्राणां त्यक्त्वा धनानि च आचार्या पितरः पुत्रा तथैव च पितामहाः मातुलाः स्वसुराः पौत्राः शाला सम्पन्निनः तथा
एतान् हन्तुम् इच्छामि ततोऽपि मधुसूदन अपि त्रैलोक्य राज्यस्य हेतो किं नु महीकृते निहत्य दार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापम् एवाशयेत् अस्मान् हत्वैतान् आदतायिनः तस्मान्नार्हा वयम् हन्तुं दार्तराष्ट्रान् च पाण्डवान् स्वजनं हि कथम् अत्वा सुखिनः श्याम माधव यद्यप्य एतेन पश्यन्ति लोकोपततचेतसः कुलक्षयकृतं दोषं मित्रतोपेशपातकम् कथं न ज्ञेयम् अस्माभिः पापात् अस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्यर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽपि भवत्युत अधर्मापि भवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वाष्णेय गायते वन्न शङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां दुःखपिण्डोदः क्रियाः दोषैर्गेहै कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते साधिधर्माः कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां च नार्दन नरके नियतं वासो भवतीति शुश्रुम अहो पथ महत्पापं कर्तुं व्यवसिता वयं यत्राद्यसुखलोपेन हन्तुं स्वजनम् उद्यताः यदि माम् अप्रतीकारम् असस्त्रं सत्रपाणयः दार्तराष्ट्रारणे हन्यो तन्मे क्षेमं तरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं तापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे कृष्ण Hare Hare Krishna, Hare Krishna, Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Rama, Hare Hare Rama, Rama, Rama Hare Hare Rama, Rama Hare Rama Hare, Rama Rama, Hare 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 Krishna, Hare Hare Krishna Krishna, Hare Krishna Krishna Krishna, Krishna Hare Krishna Hare, Hare Rama, Hare ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। श्रीमद् भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच उदस्वाकश्मलम् इदम् विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरम् अर्जुन। क्लैब्यम् आत्मगमपार्थ नैन त्वयि उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परम् तप। अर्जुन उवाच कथं भीष्ममहं संघे द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हौ वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यम् अपीह लोके हत्वार्थकामांस्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैदत्विस्म कदरन्यो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामा तेव स्थिता प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषो महदः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेदाः यच्छ्रेयसान्निचिदं ब्रूहि तन्मे शिष्यस्तेऽहं चाधि मां त्वां प्रपन्नम्। न हि प्रवक्ष्यामि मम अपनुद्यात् यच्छोदम् उच्चोषणमिन्द्रियाणाम् अवाप्य भूमौ असपत्नमृतम् राज्यं सुराणामधिचाधिपत्यम्। संजय उवाच एवं मुक्त्वा हृषीकेशं गूढाकेश परन्तप न योत्स्नायि गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच
अशोच्याननुशोचस्त्वं प्रज्ञावादांश्च भाषसे गदासु न गदासून् च न अनुशोचन्ति पण्डिताः न ते वाहं जादुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः आगमापायिना नित्या तान्ति दिक्षुस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभा समदुःख सुखं धीरं सोमृतत्वाय कल्पते न सदो विद्यते भावो न अभावो विद्यते सदः उभयोरपि दृष्टोऽन्तः स्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं तदं विनाशम् अव्ययस्यास्य न कञ्चित् कर्तुम् अर्हति अन्धवन्दा इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्मात् युध्यस्व भारत न येनं वेत्ति हन्तारं यथैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा वा न भूयः अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेद अविनाशिनं नित्यं येनम् अजमव्ययं कथं सा पुरुषः पार्थ कं घातयति हन्तिकम् वांसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं चिन्तन्ति शास्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं न दाह्योऽयम् अक्लेद्यो शोषयेव च नित्यं सर्वगतस्थानो अजलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्मादेवं विदित्वैनं न अनुशोचितुम् अर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तदापि त्वं महाबाहो नैवं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैन मन्ये शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्ममपि चावेक्ष्य न विगम्बितुम् अर्हसि धर्मादि युद्धाश्रेयो अन्यच्चक्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिना क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि तदा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्
सम्भवाविदस्य चाकीर्तिर्मरणात् अधिरिच्यते उभरदं मत्स्यन्ते त्वं महारथाः येषां तत्त्वं बहुमदो भूतो यास्यसि लाघवम् अवाच्य वादां च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखकरं नृत्यम् हरे कृष्ण हरे कृष्ण। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा मोक्ष्यसे महीम् तस्मादोत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभलाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्ध प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यावसायिकात्मिक बुद्धिर एकेह कुरु नन्दन बहुशाखन्यनन्ताश्च बुद्धयो व्यसयायिनाम् यामिमा पुष्पितां वाञ्चं प्रवदन्त्य विपाश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेषः बहुलां भोगेश्वर्य गतिं प्रति भोगेश्वर्य प्रसक्तानां तयापह्यत चेतसां व्यवसायात्मिका बुद्धिः समाधो न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनार्थ उदापनि सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते द्वैरेणं यवरं कर्म बुद्धियोगा धनञ्जय बुद्धो शरणमस्मिच्छ कृपणा कफलहेतवः बुद्धियुक्तो जहातीह उभे सकृत दुष्कृते तस्माद् योगाय युज्यस्व योग कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मिनीषणः जन्मबन्ध विनिर्मुक्तः पदं गच्छन्त्यनामयाम् यदा ते मोहकलीलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधीः किं प्रभाषेत किमासीत व्रजेत् किमम् श्रीभगवानुवाच प्रजहाति यदा कामन् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुदिग्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र नाभिस्नेह स
सप्रत्यप्याप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः अस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जरसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो यापि कौन्तेय पुरुषस्य विपिश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मन तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषु पुजायते सङ्गात् सज्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तेस्तु विषयानिन्द्रियेश्वरन् आत्मवैश्ये विर्धेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतसुखम् इन्द्रियाणां हि चरन्तां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः अस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्या जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमाणमचलं प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वात् कामाय प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामन्याः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितः पार्थ नैनां प्राप्य विमुह्यति स्थितत्वास्यामन्तकालोऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोग नाम द्वितीय अध्याय ओम श्री कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम हरे राम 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 हरे राम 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 हरे कृष्ण। ओम श्री परमात्मने नमः। अतः तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमवाप्नुयात्। श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिर्जेद्गुणैः। कर्मेन्द्रियाणि संयम्य
य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रा विचते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तः सङ्गसमाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्वध्वम् एष वोस्त्विष्टकामधुक्। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ सजीवति। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तस्य मानवः आत्मान्येव च सन्तुष्टा तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः। कर्मण्यैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि ह्येहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः। उच्छिदियुरे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्याम् उपहन्यामि मा प्रजाः। सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्वाद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन्। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान्न कृष्णविदो मन्दान् कृष्णभिन्न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निर्नासीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः। सदृशं चेष्टते स्वस्याः
प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागश्चेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनिश्चितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अविच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवान् उवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेन व्रियते वह्निः यथा दर्शो मलेन च यदोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहायत्येषां ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मनमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः हरे कृष्णा हरे कृष्णा हरे हरे कृष्णा हरे राम हरे राम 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 हरे हरे राम हरे Hare Krishna, Babita Mataji. Please unmute. Hare Krishna, Babita Mataji. Please unmute. Okay, Mataji. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Shri Krishnaya Paramatmane Namaha. Ada Chadurdodhyayah Jnana Karma Sannyasa Yogaha. Shri Bhagavan Uvacha. Ivam Vivasvate Yogam Proktavanaham Avyayam. Vivasvan Manave Praha Manurishwaga Vipravit. Evam Parampara Praptam Imam Rajashayo Viduhu. Sakale Reha Mahata. योगो नष्ट परन्तप स एवायं मय तीत्य योग प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हयेदत् उत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथं एतत् विजानीयां द्वाम् आतौ प्रोक्तवान् इति श्री भगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्न अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वाम् अधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः वक्पादेहं पुनर्जन्म नैति मां येदि सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रितः बहवो ज्ञान तपसा भूतमद्भावम् आगतः ये यदा मां प्रपद्यन्ते तं तथैव भजाम्यहं मम मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं भजन्त हि देवता क्षिप्रं हि मनुष्ये लोके सिद्धिर्भवति कर्मजा साधुर्वर्ण्यं मया सृष्टं गुणकर्म विभागश
तस्य कर्तारम् अभिमां विद्यकर्तारम् अव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म बलि स्पृहा इति मां यो विजानाति कर्मभिर्न स पत्यते एवं ज्ञात्वा कृतं कर्म पूर्वैः अपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किम् अकर्मेति कवयोऽप्य यत्र मोहिता तत्ते कर्म प्रविश्यामि यज्ञात्वा मोक्षयसे शुभात् कर्मणो हयवीत् भोक्तव्यं च विकर्मणः अकर्मणश्च भोक्तव्यं गहना कर्मणो गतिः कर्मण्यकर्मय पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्त कृत्स्नमकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जितः ज्ञानाग्नितप्त कर्माणं दम् आहु पण्डितं बुधः दत्त्वा कर्मफला संकं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृतोऽपि नैव किञ्चित् किरोति सः निराशीर्यदचित्तात्मा त्यक्त्य सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यत्रुचालाभ सन्तुष्टो द्वक्त्वादीदो विमत्सरः समसिद्धौ आसिद्धौ च कृत्वापि न निबध्यते कदसङ्कस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरद कर्म समग्रं प्रवलीयते ब्रह्मार्पणं ब्रह्मवीर ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मा कर्म समाधिना दैवम् एवापरे यज्ञं योगिन पर्युपासते ब्रह्माग्नौ अपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोतादीन् इन्द्रियाणि अन्ये सम्याग्निषु जुह्वति शक्तादीन् विषयान् अन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम मोहग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञश्च यदय संशित वृथा अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानकति रुत्वा प्राणायामपरायणः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञशिपितकल्मषा यज्ञशिष्टामृतभुजो याति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्य गुरुसत्तम एवं बहुविधा यज्ञा विदधा ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमुक्ष्यसे श्रेयान् ध्रयमयात् यज्ञात् ज्ञानयज्ञपरन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपादेन परिप्रश्नेन सेवया उपदेशयन्ति ते ज्ञानं ज्ञानिना नस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्य शेषेण द्रस्यस्यात्मन्यदेतो मयि अभिचेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्दरिष्यसि यतैतांसि समितोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते त्वत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्पर संयतीन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरे नाधिगच्छति अज्ञश्चाश्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्नयस्तकर्माणं ज्ञान संचिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्पूतं कृतस्तं ज्ञानासीनात्मनः
सिद्वैनं संशयं योगम् आदिष्टोत्तिष्ठ भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्यायः। हरि ओम। Hare Krishna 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 Hare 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 Rama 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 Hare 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 Ram Krishna Ram Ram Krishna Hare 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 Hare. Hare Rama Hare Rama. हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः। संन्यासं कर्मणां कृष्ण पुनर्योगं च संसिसि यश्चेयेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसौभतराउभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ति न पंडिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलम्। यत् सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप् तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा विजिते जितेन्द्रियः। सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् नश्वन् स्वप्नन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशी। नाद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिने सुनिशैव सपाके च पंडिताः समदर्शिनः। इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रहृष्यत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियं। स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः।
बाह्यस्पर्शे श्वसक्तात्मा निन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तः सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्याश् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण हरे ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयम योगः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी योगी च न निरग्निर्न सक्रियः यं सन्न्यासमिति प्राहु योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कच्छन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुजप्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्य तोच्यते उत्तरेदात्मनात्मानम् आत्मानमवसादये आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मानस्तस्य येनात्मैवात्मना जितः अनात्मदस्तु शत्रुस्ते वर्ततेदात्मैव शत्रुवत् जिदात्मन प्रसादस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विदितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाङ्क्षणः सुकृतन्मित्रार्युदासीनाम् अद्यश्च द्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं प्रगति स्थितः एकाकी यदसिद्धात्मा निराशीरपरिग्रहः सुसौदेशे प्रतिष्ठाय स्थिरमानसमात्मनः नात्युच्छ्रितं नादिनीसं शैलाजितकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यदसिद्धेन्द्रियक्रियः उपद्विश्यासने युज्ञात् योगमात्मविशुद्धये
समं कायत्सिरो ग्रीवन् धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारि व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति नात्यस्तु योगोऽस्ति न सैकान्तमनस्तनः न साधि स्वप्नशीलस्य जाग्रतो नैव अर्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्तयुच्यते तदा यदा दीपो निवातस्थो नेङ्गते शोभमास्मृता योगिनो यदसिद्धस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुत्रं योगसेवया यत्र सैवात्मनात्मानं पश्यन्नात्मनि दुष्यति सुगमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न सैवायं स्थिरः सलभि तत्त्वतः यं लब्ध्वा सापरं लाभं मन्यते नातिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणाभिविसार्यते तं विद्या दुःखसंयोगं वियोगं योगसंस्थितं स निश्चयेन योक्तव्यो योगो निर्विण्णसेदसा संकल्प प्रभवान् काम्यान् त्वक्ता सर्वान् शेषतः मनसैवेन्द्रिय कामं विनियम्य समन्ततः शनैः शनैरुपमेत्युद्बुद्ध्या श्रुति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तये यदो यदो निश्चरति मनः चञ्चलमस्थिरं ततस्ततो नियम्यैत आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विदगकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्यमात्मानं सर्वभूतानि सात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वज्ञमयि पश्यति तस्याहं न प्रणश्यामि सवसमे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मवं येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि सञ्चलत्वास्तः प्रमादे बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्पुरं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं सलम् अभ्यासेन तु कौन्तेय वैराग्येन स पृथ्यते असंयदात्मनो योगो दुष्प्राप्य इति मे मतिः वस्यात्मना तु यदता शक्यो वाप्तुमुपास्यतः अर्जुन उवाच अयति श्रद्धयो वेदो योगो सलितमानसः
अप्राप्य योग संसिद्धिं कामकजिं कृष्ण गच्छति कच्चिन्नो भय विप्रस्तः छिन्नाप्रमिव नश्यति अप्रतिष्ठो महाभावो विमूढो ब्रह्मणः पदिः ये धन्ये संशयं कृष्ण सेतुमर्हस्य सेत्सदः त्वतन्य संशयस्यास्य सेतानः उपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तदगच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः सुसीनां श्रीमदां गेहे योगो भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीश्रुतं तत्र तं बुद्धिसंयोगं लभते देहिकं यदते च ततो भूयः संसिद्धौ गुरुनन्दनः पूर्वाभ्यासेन तेनैव क्रियते ह्यवसोऽभिसः जिज्ञासुरभियोगस्य सप्त ब्रह्मादि वर्तते प्रयत्नात्यतामानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योक्तिको योगी ज्ञानिभ्योऽपि मदोदितः कर्मिभ्यच्छादिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तस्यतिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। हरिः ओम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम हरे कृष्ण हरे राम राम हरे हरे राम हरे राम ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमद् भगवद गीता अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवान् उवाच मय्या शक्तमनः पार्थ योगं युञ्जन् मदाश्रयः असंशयं समग्रामं मां यथा ज्ञास्यसि तत् शृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा नेह भूयो यज्ञात् वयमविष्यते। मनुष्याणां सहस्रेषु कश्चिद्यति सिद्धये यदा तमभिसिद्धानं कच्चिन्मां वेदि तत्त्वतः। भूमिरभो नलो वायुः कं मनो बुद्धिरेव च अहंकारो इदं येयं मे भिन्ना प्रकृतिरस्ततः अप्रमेयमिदस्त्वान्यं प्रकृतिं विद्धि मे परं। जीवभूतं महाबाहो ययेदं दन्यते जगत् एतद्ध्यानोऽनीनि भूतानि सर्वनीतियुपधारया अहं कृतस्नया जगतः प्रभावः प्रलयास्ततः। मातः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव
रसोहंसु कौन्तेय प्रभास्मि शशि सूर्ययोः प्राणवाः सर्ववेदेषु शब्दाः के पौरुषं ऋषु पुण्यो गन्धः पृथ्व्यां च तेजश्चास्मि विभावसौ जीवानां सर्वभूतेषु तापश्चास्मि तपास्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्विनामहं बलं बलावेतम् अस्मि कामरागविरजार्चितं धर्मवृदो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भव राजसास्तामसाश्च ये माता एवति तान् विद्धि न त्वाहं ते शूतयो मयि त्रिभिर्गुणा मयिर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मां भयाः परमं वयं दैवी यश गुणामयी माम माया दुर्दयया मामेव ये प्रपद्यन्ते मायामेतं तरन्ति ते नामं दुष्कृतिनो मूढोः प्रपद्यन्ते नारदाः मया यापहृतर्न्यायना आसुरं भवामाश्रितः चतुर्विद्या भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञास असुरता हि ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता येता भक्तिर्विशिष्यते प्रियो हि ज्ञान निनोतयार् हृतम् अहं सा च माम प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थिताः सा हि युक्तात्मा मामेवनो उत्तमं गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्त बहूनां जन्मनामन्ते ज्ञानावन् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैर्सहिता न्यायानाः प्रपद्यन्ते न्यादेवताः तं नियमाम् अस्तया प्रकृत्या नियताः स्वया यो यां तनुं यो यां तनुं भक्तः श्रद्धयार्चितुम् इच्छति तस्याचलं श्रद्धां तामेव विद्यामहं स ताया श्रद्धया युक्ताः तस्य आराध नामिहते लभते च ततः कामान् मया इव विहितान् हितान् अन्तवतु फलं तेषां
तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तां व्यक्तिमापानां मन्यन्ते माम बुद्धयाः परं माजानन्तो मम व्ययमानुतमं नाहं प्रकृशास्य सर्वशय योगमाया असंविरताः मूढोऽयं जानाति लोको मामव्ययं वेदाहं समातीतानि वर्तमानानि स अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छा देश समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोह निर्मुक्ता भजन्ते मां दृढव्रताः जरा मरण मोक्षया मांस हृदया यदन्ति ये ते ब्रह्म तद्विदुः कृतस्नम् अध्यात्मं कर्म चाकितं साधिभूतादि दैवं मां साधिह्यज्ञां च ये विदुः प्रयाणक्लेऽपि च मां जे विदुर्युक्त चेतसः। हरि ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे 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 कृष्ण राम राम हरे हरे राम हरे राम राम हरे राम कृष्ण हरे हरे कृष्ण हरे हरे कृष्ण। ओम परमात्मने नमः। अध अष्टमोऽध्यायः अक्षर ब्रह्म योगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमा अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञं कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषाच्छादिदैवतम् अधियज्ञो हमेवात्र देहे देहभृतां वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति सा मद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यार्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विसन्ति यद्यतयो वीतरागः।
यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मुन्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। ओमित्येकाक्षरं ब्रह्म यावरन् मामनुस्मरन् यः प्रयाति त्यजनं देहं तयाति परमां गतिम्। अनन्यचेताः सततं यो मां स्मरति नित्यसः तस्याहं सुलभः पार्था नित्ययुक्तस्य योगिनः। मामुपेत्य पुनर्जन्म दुःखालयमशाश्वितं नाप्नुवन्ति महात्मानः संसिद्धि परमां गताः। आ ब्रह्म भुवनाल्लोकः पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहो रात्रविदो जनाः। अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यः रागमे रात्यागमे प्रलीयन्ते तत्रैवाव्यसंज्ञके। भूतग्रामस्य एवायां भूत्वा भूत्वा प्रलीयते रात्यागमे वशः पार्था प्रभवत्यः रागमे। परस्तस्मात् तु भावोऽन्यो व्यक्तो व्यक्ता सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम। पुरुषस्ता परत्पाद्धा भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततं। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः। धूमो रात्रिस्तदा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते। शुक्लकृष्णे गति हेते जगतः शाश्वते मते एकया यत्यनावृत्तिम् अन्यया वर्तते पुनः। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। श्री हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे हरे राम हरे राम हरे हरे राम हरे। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्र इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि। मया तदमिदं सर्वं जगदव्यक्तमूर्तिनां मस्थानि सर्वभूतानि न चाहं तेष्वस्थितः
न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षय पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरं मोघाशामोघकर्माणः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्त्यन्तश्च मां भक्त्या नित्ययुक्तो उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निर्हुतम् अहमग्निरहं हुतं पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययं तपाम्यहमहं वर्षं निगृहामृतसृजानि च अमृतं चैव मृत्युश्च सदसच्चाहमौषधं त्रैविद्यमाम सोमपापपूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्राप्स्यन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्वस्ति न प्रियः न भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः समयव्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि
न मे भक्त प्रणश्यति मां हि पार्थव्यपाश्रित्यः येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजश्च यस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मनाम भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वेश्यसि युक्त्वैवम् आत्मानं मत्परायणम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। हरे कृष्णा हरे Hare कृष्णा Krishna, Hare Krishna Krishna, Hare Krishna Hare Krishna, Rama, Hare Hare Rama, Hare, Rama Hare Rama, Hare Rama, Hare. Hare Rama, Rama Rama, Hare Hare Hare. Hare Rama, Hare Hare Rama, Krishna, Rama Hare Rama, Hare Krishna, Krishna Hare. Krishna, Hare Rama. ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः। श्री भगवानुवाच भूव एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणः प्रभुवं नमः शयः अहमादिर्हि देवानां महिषीणां च सर्वशः यो मां जम्नादिं च वेत्ति लोकमहेश्वरम् असम्मूढा समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहा क्षमा सत्यं तमः शमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिः दानं यशो यशः भवन्ति भावा भूतानां मत् एव पृथग्विधाः महर्षयः सप्तपूर्वे चत्वारो मनस्तथा मद्भावा मानसा जाता येषां लोके इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्वितः मच्चिता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजताम प्रीतिपूर्वकं ददाम बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकं पार्थ मामज्ञानजं तमः नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता परं ब्रह्म परं धामं पवित्रं परं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वामिषया सर्वे देवर्षिर्नारदस्तथा अशितो देवलो व्यासः यं चैव ब्रवीष मे सर्वमेतद्वितं दितं मन्ये यन्मावतसि केशव न हि ते भगवन् व्यक्तिं देवानदानवाः त्वमेवात्मनात्मानं हेतुतं पुरुषोत्तम भूतभावनभूतेषु देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतया याभिर्विभूतिभिर्लोका निमास्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिंस्त्वां सदा प्रचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं किं स जनार्दन भूयः कथय चित्तिर्हि शृणुतेनास्ति मे मृतम् अन्तं श्रीभगवानुवाच अन्त ते कथिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः पुरुषेश्च नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्य मध्यं च भूतानामन्ति एव च
आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरंशुमान् मारीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्कराश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि देवोषकरिणामहं पुरोधसां च मुख्यं मां वित्तिपाठबृहस्पतिं सेनानीनामहं स्कन्धा सरसामस्य सागरः महर्षीणां द्यूरहं गिरामस्यमेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैषवसमश्वानां विद्यमाममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं वज्रं हेमूनामस्मि कामधुक् गजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वर्गो यादसामुहं चित्रणामर्यमा चास्मि तमासंयमतामहम् प्रह्लादाचस्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं दैत्यस्य पक्षिणां पवनः पवतामस्मि रामः शस्त्रधृतामहं दशानां मकरश्चास्मि स्फूर्तसामस्मि जाह्नवी सर्गाणामाद्यन्तस्य मध्यं चैवाहमर्जुन अध्यात्मविद्यानां स्वाधा प्रवतामहम् अक्षराणां मकारोऽस्मि द्वन्द्वः समासस्य च अहमेवाक्षय कालो आताहं विश्वतो मुखः मृत्यु सर्वहरश्चाहं उद्भवश्च भविष्यतां कीर्तिः शिवार्चिनारीणां वेदातिशमः व्यर्थां तथा साम्नां गायत्री छन्दसामहं मासान् नामहं जयोमस्मि मया व्यवसायो तन्तुतमयतामस्मितां मौनं चैवास्तु प्रियाणां ज्ञानभतामहं यच्चापि सर्वभूतानां तं तदहमर् न तदस्नाय तस्तान्ना चराचरं नान्तूर्ति मम दिव्यानां नां पनन् देशतो विश्वरूपया यत्तत्त्वं एव वा तत्तदेव अवगच्छत्वं संभवम् अथवा बहुतेन विष्णव्याहन्तं कृष्णं कांशेतो जडवत ॐ तत्सत् श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दशमोऽध्यायः हरि ओं तत्सत् हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण माताजी, हरे कृष्ण प्रभुजी। अदैकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदानुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तारसो मया
तत्त्वकमलपत्राक्ष महात्मामपि चाद्वयम् एवमेतत् यदा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम मन्यसे यदि तत्त्वक्तं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतकोटिसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रानस्मिन् मरुतस्तदा बहून्यदृष्टपूर्वाणि पश्चाच्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्चात् सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव सचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वर्यम् संजय उवाच एवमुक्त्या ततो राज्यं महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वर्यम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोज्जुतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि बा सदृशी सा सस्तस्य महात्मनः तत्रैकस्तं जगत्कृत्यं प्रविभक्तमनेकदा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा ततः सा विस्मया विष्णुः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेवे सर्वांस्तदा भूतविशेषसज्ञान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरङ्गाश्च दिव्यान् अनेकबाहुधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्न मज्जन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिनं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तां दीप्तानलार्क्य द्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निधानं तमव्ययं शाश्वत सर्वगोप्त्रां सनातनस्थं पुरुषो मतो मे अनादिमज्जान्तमज्जन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशक्रं स्वतेजसा विश्वविदप्तपन्तम् ध्रुवा पृथिव्योरिदमनन्तरं हि व्याप्तं सर्वं अनेकां सन्ति केचिद्गीतां योगन्ति स्वस्ति धृत्या महर्षि सिद्धसंज्ञां स्तुवन्ति त्वां स्तुतिभिः पुष्कराभिः रुद्रादिश्च वसवो ये च साध्यां विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसंज्ञां ते त्वां विस्मिताश्चर्य रूपं महत् हरे कृष्णा माता जी। हरे कृष्णा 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 हरे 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 राम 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 हरे चित्रा माता जी। हरे कृष्णा। माता जी, can you please recite? The reciter has From 23, no? Yes, Mata ji. Hare Krishna. रूपं महत्ते बहुवक्त्रा नेत्रं महाबाहो बाहु बहुरूपादं
बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नाभस्पर्शं दीप्तम् अनेकवर्णम् विशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वा वै कालनालसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावना पालसङ्गैः भीष्मो द्रोणसूतपुत्र तथासौ सहास्मदयै प्रपियोधमुख्यैः वक्त्राणि ते त्वरामान विशन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलङ्गदशान् नेत्रसु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रम् एवाभिमुखद्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राणि अभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमान समन्ताः लोकान् समाग्रह वदनैर्ज्वलद्दिभिः तेजोभिरापूर्य जगत् समग्रं वासस्तवोघ्रा प्रतपन्ति विष्णु आख्याहि मे को भवान् उग्ररूपः नमोऽस्तु ते देवभरा प्रसिद्धाः विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकस्य कृत्प्रवृद्धः लोका समाहृतम् इह प्रवृत्ताः ऋतेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्ययन्केषु योधाः तस्मात् त्वम् उत्तिष्ठ यशो लभस्व जित्वा शत्रुं भुङ्क्ष्व राज्यं समृद्धम् मयैव ते निहता पूर्वम् एव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा अपि योधवीरान् मया हतां स्वां जहिमा व्यवस्थिता युध्यस्व जेतासि रणे सपत्नम् संजय उवाच एतत् श्रुत्वा वाचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीत प्रणम्य अर्जुन उवाच ताने ऋषिकेश तव प्रकीर्त्या जगत्प्रहस्यत् अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च ते स्नानमेरन्महात्मन् गरीयसे ब्रह्मणोऽप्य आदिकर्त्रे अनन्तदेवेश जगन्निवास त्वामक्षरं सद् असत् तत्परं यत् हरे कृष्ण Hare Krishna Mataji. Yes. Yes. Vidyunmala Mataji. If the Hare network Krishna, is stable, you can Mataji. please continue Mataji. Thank you Chitra Mataji. Hare Krishna. हरे कृष्ण Shall I start, Mataji? Yes Mataji. Mataji shloka number 38. Madide. Hari Om. Okay, Mataji. Tvamadev Purusha Purana
तमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वयोमोऽग्निर्वर्णः शशाङ्गा प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादपृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासाद्धमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोदवाप्यच्युत तत्समक्षं दक्षामये त्वमहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च बुद्धिर्गुरीयं त्वत्क्षमोस्तव्यधिकं कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभावः तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्यः प्रियः प्रियायार्हरिसेवडु अदृष्टपूर्वं हृतोऽस्मि दृष्ट्या येन च प्रव्यदितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तं इच्छामि त्वां द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाज्यं तन्मे धन्येन दृष्टपूर्वम् न वेदयज्ञार्जयन्नेन दानेन च क्रियाभिर्न तपोभिरुग्रै एवं रूपः शक्याहं नु लोके द्रष्टुं जनन्येन कुरु प्रवीर मा ते व्यदा मा च विमूढभावो दृष्टा रूपं घोरमीदृश्यमेदं रूपेदभिप्रीतमनः पुनश्च तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तदोक्त्या स्वकं रूपं दर्शयामास भूयः आश्वासयामास तभीतमेनं भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्टेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृतः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वैदेर्न तपसा न दानेन न चेज्जया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्यात्मनन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः संयवर्त्यतः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपण दर्शनयोगो नाम एकादशाध्याय समाप्तः हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे हरे राम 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 हरे राम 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 हरे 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 कृष्ण अथ द्वादशोऽध्याय अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ततमा मताः ये तत्क्षरमनिर्देशं
अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियन्नेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यास्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धृता मृत्युसंसारसागरात् भवामि निचिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आद्यस्व मयि बुद्धिं निवेश्य निवसंशिष्य मय्येव अत ध्रुवं न संशयः अथ चिन्तं समादातुं न शक्नोषि मयि स्तरम् अभ्यास योगेन ततो मामि चान्तुं धनञ्जय अभ्यासे अपि समर्थोऽसि मत्कर्म परमो भव मदर्थं हि कर्माणि कुर्वन् सिद्धिं मवाप्स्यसि अथेतदप्यशक्तोऽसि कृतं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानाद् ध्यानं विशेष्यते ध्यानात् कर्मफलत्यागं त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्री करुण एव च निर्ममो निरहङ्कार समदुःखसुखशमी सन्तुष्ट सततं योगी यथात्मा दृढनिश्चयः मय्यार्पिता मनोर्बुद्धिर् यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकानो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स मे प्रियः अनपेक्ष शुचिर्दक्षत् उदासीनो गतव्यर्थः सर्वरम्भा परित्यागी यो मद्भक्तः स मे प्रियः यो न हर्षति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् स मे प्रियः समः शत्रौ च मित्रे च तथा मान अपमानयोः शीतोष्ण सुख दुःखेषु समसङ्गविवर्जितः तुल्यनिन्दा स्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्त्रीभक्तिर्भक्तिमान् मे प्रियो नरः हेतुधर्ममृतामिदं यथा यथोक्तं पर्युपासते श्रद्धादानां मत्परमां भक्तास्ते अतीव मे प्रियः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण माताजी। ओम श्री कृष्ण परमात्मने नमः। अदा त्रयोदशाध्यायः क्षेत्र क्षेत्रज्ञ विभागयोः। अर्जुन उवाच प्रकृतिं सैव पुरुषं सैव क्षेत्रं क्षेत्रज्ञं एव च एतत् वेदितुं गच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रं यद्यभिधीयते एतत् वेत्ति तं प्राहुः क्षेत्रज्ञ इद तद्विदः। क्षेत्रज्ञं चाभिमां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्र क्षेत्रज्ञोर्ज्ञानं यत्तज्ज्ञानं मदं मम तत् क्षेत्रं यच्छात्रु च यद्विहारि यदश्च यत्
ससयो प्रभावस्य तत्समासेन सेमे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेमवद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो महाबुद्धिरव्यक्तमेव च इन्द्रियाणि दशैहं च पञ्चेन्द्रियगोचराः इत्ताद्वेष सुखं दुःखं सङ्गादस्येदनातृदिः एतत् क्षेत्रं समासेन सविहारम् उदाहृतम् अमानित्वम् अदम्भित्वम् अहिंसा शान्तिरार्जवम् आसार्यो भाषणं सौषं स्थैर्यम् आत्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषाणुदर्शनम् असक्तिरनभिष्वङ्क पुत्रदारगृहादिषु नित्यं समसिद्धत्वं शिष्टानिष्टो बुद्धिषु मयि सानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् हरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत्तदोऽन्यथा ज्ञेयं यत्तत् प्रविश्यामि यज्ञात्वामृतम् अश्नुते अनादिमत्परब्रह्म न सत्तन्नासत् उच्यते सर्वदा पाणिपादं तत् सर्वदोषिशिरोमुखं सर्वदक्षिणमल्लोहे सर्वम् आवृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् असरं सरमेव च सूक्ष्मवात्वत् अजिज्ञेयं दूरस्थं सान्दिहे सतत् अविभक्तं स भूतेषु विभक्तम् इव संस्थितं भूतभर्तृसस्तज्ञेयं किरसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं सोक्तं समासदाः मद्भक्तये तत् विज्ञाय मद्भावो वबध्यते प्रकृतिं पुरुषं सैव विद्यनादि उभावपि विहारं शवगुणां सैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि पुङ्क्ते प्रतिज्ञान् गुणान् कारणं गुणसङ्गोऽस्य सप्तसत्योनिजन्मसु उपद्रष्टानुमन्दा च भर्ता भोक्ता महेश्वरः परमात्मेति साप्युक्तो देहेऽस्मिन् पुरुषः परम् ययेयं वेत्ति पुरुषं प्रकृतिं सगुणैः सह सर्वदा वर्तमानोऽपि न स भूषयो विचार्यते ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन सापरे अन्ये तेवम् अजानन्त श्रद्धान्येऽप्युपासते देवी साधितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्चायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि परदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यस्व अविनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि हिनस्ति आत्मनात्मानं ददो याति परां गतिं तत्कृदैव स कर्माणि
क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अहर्तारं स पश्यति यदा भूतप्रदग्भावम् येहस्तम् अनुपश्यति तद एव स विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते तदा यदा सर्वगतं संशम्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते यदा प्रकाश्यात् तत्येह कृष्णं लोहं इमं रवि क्षेत्रं क्षेत्रि तदा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञोर्येवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं स ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योग नाम त्रयोदशाध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम हरे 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 कृष्णा। ओम बोले माता जी चले। हरे कृष्ण माता जी, यस प्लीज। हरे कृष्णा माता जी। ओम श्री परमात्मने नमः। अथ चतुर्दशो अध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यतन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदपिता। सत्त्वं रजस्तम इति गुणा प्रकृति संभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमानमायम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ। रजो रागात्मकं विद्धि तृष्णा संगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम्। तमस्तज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालयस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमसत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिः प्रारम्भः कर्मणामशामस्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि मूढयोनिषु जायते।
कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अगो गच्छन्ति तामसाः नान्यं गुणेभ्यः यथा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मत्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्यु जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्या न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्क्ते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्य तुल्यो मित्रारिपक्षयोः सर्वारंभ परित्यागी गुणातीत स उच्यते मां च योऽव्यापिचारेण भक्ति योगेन सेवते स गुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य च सुखसैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः सर्वं कृष्णार्पणमस्तु। कृष्ण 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 हरे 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 राम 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 कृष्ण हरे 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 राम हरे राम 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 हरे राम हरे हरे राम हरे राम राम ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतस्तस्य शाखा गुणप्रवर्धा विषप्रवाला अधश्च मूलानि सन्ततानि कर्माणुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदन्तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवर्ते प्रसुता पुराणी निर्माणे मोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तिकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गे गच्छन्ते मूढा पदमव्यन्तत् न तद्भासते सूर्यो न शशाङ्को न पावकाः यद् गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवे लोके जीवे भूतः सनातनः
मनःस्रष्टानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्कामतीश्वराः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रै चक्षुस्पर्शनै च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं दृश्यानुपासेवते उत्क्रमन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ते ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो व्याकृतात्मानो नैनं पश्यन्त्यचेतसाः यदादित्यगतं तेजो जगद्भासतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहं मोजसा पुष्णामि चोदसी सर्व सोमो भूत्वा रसात्मकाः अहं वैष्णवान् वरो भूत्वा प्राणिना देहमाश्रिताः प्राणसमायुक्ता पचाम्यं यहि चतुर्विधम् सर्वस्वचाहं हृदि सन्निविष्टो मत्तस्य स्मृति ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान् कृत्वेदविदेव चाहम् द्वाविमगुरुपुरुषौ लोके क्षरक्षाक्षर एव च सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषौ स्तन्य परमात्मे युदाहताः यो लोकात्रयमाविश्य बिभर्तय ईश्वराः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदेश्च पतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं सा सर्वविद भजति मां सर्वभावेन भारत इति गुह्यतं शास्त्रम् मोक्ता मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Rama Hare Rama Rama षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपैशुनम् दया भूतेषु लोलुप्त्वं माधवं धीरचापलम् तेजक्षमा धृतिश्चौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽतिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव असुर एव च दैवो विस्तरशः
प्रोक्त आसुरं पार्थ मे शृणुः प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानो अल्पबुद्धयः प्रभवन्त्युग्रकर्माण क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रु हनिष्ये चापरानपि ईश्वरो अहमहं भोगी सिद्धोऽहं बलवान् सुखी आडो अभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य नित्यज्ञानविमोहिताः अनेकचित्तविभ्रान्त मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विता यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिता मामात्मा परदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानः द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रम् शोभान् आसुरीष्टेव योनिषु आसुरीं योनिपापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वास्त्रैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे वैवासुर संपद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम राम हरे हरे
श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ता कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मायिचैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विकप्रियाः कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसश्रेष्ठा दुःखशोकामयाप्रदाः यातयामङ्गतरसं पूतिपर्यूषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं। विधिहीनं सृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजज्ञ गुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनःप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया पर्यातप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कार्यमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम्। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदाहृतम्। दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम्। यत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः
ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादुमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सशब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सादिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केश निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपःकर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपःकर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्ट कुशलं कर्म कुशले नानुषज्यते त्यागी सत्त्वमसमाविष्टो मेधावी छिन्न संशयः। न हि देयभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागी यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक्चेष्ट दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत्कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्र
तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न बध्यते ज्ञानैज्ञेयं परिज्ञात त्रिविधा कर्म चोदना कर्णं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंज्ञाने यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्यमीक्षते अविभक्तं विभक्तेषु यज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावं पृथक्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतकृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु काम्येप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासन् तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नवांवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुर्लब्धो हिंसात्मको शुचिः हर्षशोकान्वितकर्ता राजसः परिकीर्तितः अयुक्तप्राकृतस्तब्धः नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनःप्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या तति सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं तिधानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासद्रमते दुःखान्ते च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिया तत्सुखं राजसं स्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदारतम् न तदस्ति प्रतिमा वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि
स्वभावप्रभवैर्गुणैः शमोधमस्तपःशौचं क्षान्तिरार्जवमेव च ज्ञानमिज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः सकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं सकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयं स्वधर्मो विगुणः परधर्मात्मस्वनिष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्वाव्रताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृह नैष्कर्म सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्नो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय इष्टज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीनि विषयांस् त्यक्त्वा रागद्वेषो युधस्य च युक्तसेवी लघ्वाशी यतवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामभिजानाति यावन्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मत्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत्त्वम् अहङ्कारं न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैषिव व्यवसायेस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यतरं मया इमृष्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति यैमं परमं गुह्यं मद्भक्तत्वेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः द्वैतः न च मे तस्मात् अन्यप्रियतरो भुवि अध्येष्यते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धवान् न सूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान्
प्राप्नुयात् पुण्यकर्मणाम् कच्चिदे च श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रनष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोह स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादाच्युतवान् एतद् गुह्यमहं परं योगं योगीश्वरात् कृष्णात् साक्षात् कथयत स्वयं। राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं पश्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमध्यद्भुतं हरेः विस्मयो मे महान् राजन् पश्यामि च पुनः पुनः। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। हरे नमः हरे नमः हरे हरे कृष्णा नमः कृष्ण हरे हरे कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा राम राम हरे राम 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 हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण हरे हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे राम। हरे कृष्णा प्रभु जी, दंडवत प्रणाम। Hare Krishna, everybody. So nice. Happy to see all of you chanting Bhagavad Gita. Okay. So we wish next time, maybe very soon, we all can sit in the temple and 300, 400 of us chant together. Okay. So nice. Please continue this. Gita Shastra Midam Punyam Ya Pate Prayata Puman Vishnu Padam Abhapunoti Bhaya Shokadi Varjita. Anybody chants Bhagavad Gita and hear the vibration? This is coming from the mouth of Govinda, Krishna. So it gives us a process to reach his lotus feet. Krishna is very kindly given the message of Bhagavad Gita. And even the vibration of the message of Bhagavad Gita purifies our hearts. So thank you very much for chanting. Try to sincerely read Bhagavad Gita every day. You know, we have various courses, 1, 2, 3, 4, 5. Do participate. And Ekadashi is a very auspicious day for chanting Gita and also for doing some seva for the temple. Temple, I think you have already seen. All I can do is give you a small snippet. Yeah, can you all see this? Now the stage, we are on the stage. Right side, the ashram, you can see it's almost, we have finished. And this is the ashram is superstructure is finished. We are working within 3 months to finish the superstructure of the temple. Presently, we finished all the pillars done. And now the superstructure of this will get ready. The next building, the guest house will start very soon. So try if you can participate, and today is auspicious day so that we can push this construction as fast as possible. Okay. Hare Krishna, everybody. Thank you so much. Keep chanting, keep reading Bhagavad Gita. Hare Krishna Prabhuji. Krishna Prabhuji. Hare Krishna Prabhuji. Hare Krishna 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 Hare Krishna. Krishna Hare Krishna.